प्रथमस्तु महाज्वालो द्वितीयस्तु मृगेसरी वज्जनखस्तृतीयस्तु चतुर्थस्तु विदारणः सिंहास्य पञ्चमं चैव षष्ठः कश्यपनन्दनः सप्तमं दैत्यहन्ता च अष्टमं देववल्लभः नवमं प्रह्लादवरदः दशमं नागहस्तकः एकादशं महारौद्रः द्वादशं करुणानिधिः एतद्वादश नामानि नृसिंहस्य महात्मनः मन्त्रराजं तु विख्यातं सर्वपापहरं शुभं क्षयापस्मारकुष्ठादि तापज्वरनिवारणम् राजद्वारे पथे घोरे सङ्ग्रामेषु वनान्तरे गिरिकन्दरखेरण्ये व्याघ्रचूरमहोरगे आवर्तने सहस्रेण लभते वाञ्छितं फलम् इति पुराणोक्त श्री नरसिंह द्वादश नाम स्तोत्रम्। प्रथमस्तु महाज्वालो द्वितीयस्तु मृगेसरी